गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। माता पितृभ्यो नमः। श्रीमन्नारायण रामानुजतिभ्यो नमः। श्रीमते रामानुजाय नमः। ओम नमो वेंकटेशाय। ತುಮಕುಂಟ ಸ್ವಯಂಭೂ సింహముఖ శ్రీ కళ్యాణ వెంకటేశ్వర స్వామి దేవాలయంలో ప్రతిరోజు కూడా వేద పఠనంలో భాగంగా ఈరోజు హరి ఓం तममृक्षन्तवाजिनमुपस्थे अधिदेदरिदि विप्रातो अन्याधिया सङ्गावो अभ्यनूषतः सहस्रदारमक्षितम् इन्दुं धर्तारमादिवः तं वेदां वेदया गीयन् पवमानमदिद्यविः नर्नसिम्बोरिदायसं तमयन्पुरिजोर्धिया संवसानं विवस्वतः पतिं वाचो अदाभ्यं तं सानवधिजामयो हरिं हिन्वन्यद्रिभिः हर्यतम्बोरिचक्षसं तं त्वा हिन्वन्ति वेदसः पवमानगिरावृदम् इन्दविन्द्राय मत्सरम्। ॐ शान्ति शान्ति शान्ति।